मनोञ्जयं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वसिष्ठं वाताज्मजवानऋतमुख्यं श्रीरामदूतं शरणं प्रबद्धे इति श्रीहनुमन्त प्रारम्भ ॐ श्री अञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मनाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवीमुद्राप्रदायकाय नमः ॐ अशोकवाणिते त्रय नमः ॐ सर्वमायाविमञ्जनाय नमः ॐ सर्वबन्धविमोक्त्रे नमः ॐ रक्षो नमः ॐ वरविद्यापरिहराय नमः ॐ परशौर्यविनाशाय नमः ॐ परमन्त्रनिराकर्ते नमः ॐ परमन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनेशया कृते नमः ॐ सर्वदुःखहराय नमः सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातध्रुम्रमुलस्ताय नमः ॐ सर्वमन्त्रस्वरूपतये नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकालाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्प्रदकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यचतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीपितमते नमः ॐ सञ्चलद्वाय सन्नभुल्लवाय शिकोद्वजालाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमुक्त्रे नमः ॐ शङ्कबन्धविमोचनाय नमः ॐ सागरोत्तकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवयने नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ॐ सीताशोकनिवारणाय नमः ॐ अञ्जनागर्भसम्भुताय नमः ॐ बालार्कसदृशनाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महादूतये नमः ॐ चिरञ्जीविणे नमः ॐ रामभक्ताय नमः ॐ दर्काय विघातनकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनभाय नमः ॐ पञ्चवक्राय नमः ॐ महातपसे नमः ॐ लङ्किनीभञ्जकाय नमः ॐ श्रीमते नमः ॐ सिंहकाप्राणभञ्जनाय नमः ॐ गन्धमाधानशैलताय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसविचाय नमः ॐ धीराय नमः ॐ शुराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुरार्चितकाय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ पूजिताय नमः ॐ कपन्दलिमार्णङ्कमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवाय सन्धात्रे नमः ॐ महारावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वाग्धीशाय नमः ॐ नव्यान्यकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः ॐ महात्स्वसलाय नमः ॐ महात्मने नमः ॐ सञ्जीवनगात्रे नमः ॐ सूचये नमः ॐ वाग्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमिप्रमथनाय नमः ॐ हरिमर्कटमर्टकाडाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमहापदसेनाय नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः ॐ वग्रनकाय नमः ॐ रुद्रवीर्यसमुद्रवाय नमः ॐ हनुमतये नमः ॐ सौवासिने नमः ॐ शरपञ्जरवेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बन्तिप्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवाधुरन्धराय नमः इति श्रीहनुमन्त समाप्तम्